संस्कृता मे भवेद् वाणी संस्कृतं मे भवेन्मनः संस्कृतो मे भवेत् कायः संस्कृतं मम जीवनम्। नमो नमः सर्वेभ्यः। अमेरिका स्थितैः मित्रैः आचार्य घनश्याम रेग्मी प्रभृतिभिः विनिर्मिते संस्कृतं वद इति फेसबुक सञ्जाले अद्य संस्कृत भाषायाः अंतर्राष्ट्रीय उपयोगिता आवश्यकता वा इति विषये किमपि वक्तुम् अहं निमन्त्रितोऽस्मि। भवतः सर्वान् धन्यवादं व्याहरामि, यतोहि भवद्भिः सर्वैः अयम् अवसरः प्रदत्तः। अन्ताराष्ट्रीय जगति संस्कृतस्य आवश्यकता। अत्र श्रोतृरूपेण उपस्थिताः ये केऽपि वरिष्ठाः जनाः, मित्रबान्धवाः, भारतवर्षस्य जनाः, अमेरिकादेशस्थ जनाः, ऑस्ट्रेलियादेशस्य जनाः ये केचन सन्ति, तान् सर्वान् अहं सादरं वन्दे। आदौ अन्ताराष्ट्रीय जगति संस्कृतस्य आवश्यकता इति विषये बोधनात् पूर्वं, ज्ञानात् पूर्वं किं संस्कृतम् इति किञ्चित् अस्माभिः अवधेयम्। यतोहि संस्कृत ज्ञानं विना तस्य उपयोगिता विषये अस्माभिः चिन्तयितुं न शक्यते। संस्कृत विषये अस्माकं पूर्वजाः शास्त्राणि च वदन्ति। संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः अन्वाख्याता या दैवी वाक् वर्तते तदेव संस्कृतम् अस्ति। संस्कृतम् इति श्रवण मात्रेण, संस्कृतम् इति पदश्रवण मात्रेण सनातन संस्कृतेः स्मरणं जायते, वेदानां स्मरणं जायते, पुराणानां स्मरणं जायते, सर्वशास्त्राणां स्मरणं जायते, प्राचीन सभ्यतायाः स्मरणं जायते। संस्कृतम् इति शब्द श्रवण मात्रेण कश्चन विलक्षणः संस्कारः अस्माकं मस्तिष्के समुदेति इति एतत् शब्दस्य वैशिष्ट्यं वर्तते। संस्कृतम् इति पर्याप्तं वर्तते। व्याकरण विश्वविद्यालयः, वेद विश्वविद्यालय इति कथनस्य आवश्यकता न भवति। अतः एव संस्कृत विश्वविद्यालयः इति स्थापितः वर्तते। बहवः संस्कृत विश्वविद्यालयाः सञ्जाताः। तर्हि संस्कृत इति पदग्रहणेन तत्र स्थितानां सर्वेषां शास्त्राणां बोधः जायते। अथ च संस्कृतात् समुद्भूताः या काश्चन भाषाः सन्ति, या काश्चन संस्कृतयः सन्ति, परम्पराः सन्ति, सम्प्रदायाः सन्ति, तेषामपि बोधः जायते, तासामपि बोधः जायते। अतः एव संस्कृतम् इति पदं सर्वैः अस्माभिः स्वीकृतं वर्तते, पूर्वजैः स्वीकृतं वर्तते। संस्कृतं किमर्थम्? किमर्थं संस्कृतम् अध्येतव्यम् इत्यत्र बहुभिः जनैः तत्र उक्तं वर्तते शास्त्रेषु। तद् अहं पूर्वं किञ्चित् उपस्थापयितुम् इच्छामि। एकेन विदुषा कथितं, जानाति विविधा भाषा, जानाति विविधा कलाः, आत्मानं नैव जानाति यो न जानाति संस्कृतम्। संस्कृतम् इत्युक्ते
संस्कृत शास्त्राणि यह न जानाति स आत्मानं न जानाति, आत्मज्ञानं तस्य न जायते। कोहम कुत आयातः अस्मिन् जगति तले किं करणीयम् इत्यस्य ज्ञानमेव तस्य न जायते यदि संस्कृतं न ज्ञायते तदा इति उक्तं वर्तते। विज्ञानं शिल्प साहित्यं दर्शनं सार्वदेशिकम् अंतरा संस्कृत ज्ञानं परिपूर्णं न जायते इत्यपि उक्तम्। विज्ञानस्य यत्किमपि ज्ञानं भवेत्, शिल्प साहित्यं भवेत्, शिल्प विद्या भवेत्, सार्वदेशिकं भवेत् साहित्यम, अंतरा संस्कृत ज्ञानम विदाउट संस्कृत नॉलेज यदि तत्र संस्कृतं नास्ति परिपूर्णं न जायते, तत्र पूर्णता न आयाति। किंचित ज्ञानं भवति, कार्यं चलति, जागतिकं कार्यं प्रचलति, परन्तु परिपूर्णता तत्र नैव आयाति इति विदुषां मतं वर्तते। विदुषां ऋतं भरत प्रज्ञानां सदसद विवेक संपन्नानां विदुषां इदं मतं वर्तते। अपरेण एकेन विदुषा कथितम् अधीतान्य भाषा प्रतिष्ठापि लब्धा प्रभूतं नु प्राप्तं धनं भाग्ययोगात्। अन्या भाषाः अधीताः प्रतिष्ठा अपि लब्धा श्रेष्ठ पदानि अपि विभूषितानि धनम अपि अर्जितम् किंतु कृतं देववाणी परम नो मनश्चेत् ततो जीवनं निष्फलं नैव शंका। शंकैव नास्ति, जीवनं निष्फलं जायते। तत्र प्राच्य पाश्चात्य भेदः नास्ति, भवद्भिः विचारणीयम्। एतद् यद् उच्यते तत् केवलं भारतस्य कृते नेपालस्य कृते न उच्यते। यत्र यत्र मानवाः सन्ति सर्वेषां मानवानां कृते एतत् उच्यते। अत्र देशभेदः न कृतः संस्कृतभाषया, जातिभेदः न कृतः, धर्मभेदोऽपि न कृतः। सर्वमानवाः संस्कृतविषयस्य अधिकारिणः, संस्कृतशास्त्राणाम् अधिकारिणः, सर्वे प्रपत्तेरधिकारिणो मताः। तथैव संस्कृतस्यापि सर्वे अधिकारिणः वर्तन्ते। बहवः साधवः भवन्ति, धार्मिकाः भवन्ति, धर्माचरणं कुर्वन्ति, परन्तु संस्कृतं प्रति ध्यानं न ददति। तेषां कृते उच्यते कृते स्नान संधे कृता देव पूजा कृतं सत्तपः संस्कृतं दान कार्यम कृता देववाणी परम नो मनश्चेत् ततो जीवनं निष्फलं नैव शंका। संध्यापि क्रियते, स्नानमपि क्रियते, दानमपि क्रियते, सर्वं क्रियते, परन्तु देववाणी परम मनः न क्रियते। मनः तत्र न युज्यते, शास्त्राणां ज्ञानं न क्रियते, तत्त्वज्ञानं न विधीयते, ततो जीवनं निष्फलं नैव शंका। जननं मरणम् इति सुलभम् अस्ति जगति तले, सर्वे जायन्ते म्रियन्ते च, परन्तु ज्ञानरहितानां जीवनं न जीवनम् इति विज्ञेयम्। अथ च संस्कृतशास्त्रे ये विचाराः प्रदर्शिताः ते सर्वे अंतरराष्ट्रीयरूपेण प्रदर्शिताः सन्ति। अंतरराष्ट्रीय, अंतरराष्ट्रीय, अन्ताराष्ट्रीय, आन्ताराष्ट्रीय इति विभिन्नरूपेण प्रयोगाः क्रियन्ते, परन्तु मया तत्र सम्यक् विचार्य एतत् पदं चितं
अंतरराष्ट्रीय इति अहम स्वीकरोमि। तत्र बहवः विषयाः सन्ति किमर्थम् एतत् कृतम् इति। तर्हि संस्कृतस्य विषयाः देशकालम् अतिक्रम्य वर्णिताः सन्ति। सर्वे ज्ञायते, भवद्भिरपि ज्ञायते, अस्माभिरपि ज्ञायते, जनाः जानन्ति संस्कृताध्ययनशीलाः। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। उदारचरितानां तु वसुधैव कुटुम्बकम्। सारा संसार एक परिवार। यत्र विश्वं भवत्येकनीडम् यत्र यस्मिन् ब्रह्म तत्त्वे विज्ञाते अथवा यस्मिन् संस्कृत शास्त्रे विज्ञाते विश्वं सर्वं जगत् एकनीडं भवति सर्वे भेदभावाः अस्तंगता भवन्ति। सा प्रथमा संस्कृतिर्विश्ववारा। विश्ववारा इति विश्वं वरयते सर्वत्र विश्वे प्रसरणशीला सा प्रथमा संस्कृति इति वैदिकी संस्कृति प्रतिपादिता। बहु प्राचीन काले मनुस्मृतौ ऋषिभिः लिखितम् एतद्देश प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। न केवलम आर्यावर्ते न केवलम भारतवर्षे अपितु तत्र उक्तं पृथिव्यां। कथनस्य तात्पर्यम् इदं यत् अंतरराष्ट्रीय स्वरूपं संस्कृतस्य यदि अस्माभिः मन्यते स्वीक्रियते आवश्यकता तस्य प्रतिपाद्यते ततः पूर्वम् अस्माभिः इदं विचारणीयं यत् संस्कृतभाषायां विद्यमानेषु ग्रन्थेषु सार्वभौमिकाः विचाराः कियन्तः सन्ति न वा। यदि सार्वभौमिकाः विचाराः सन्ति तदा अंतरराष्ट्रीयत्वं स्वयमेव तत्र समायाति। एवं रीत्या अस्माभिः संस्कृतशास्त्राणां वेदादिशास्त्राणां परिशीलनं क्रियते तत्र सर्वत्र मानवोद्धारस्य चर्चा तत्र समायाति। मानवानां कथं समुन्नतिः स्यात् तत्र देशचर्चा नास्ति। अतः भवद्भिः यः विषयः स्थापितः स विषयः अतीव उपयुक्तः वर्तते। तस्य प्रमाणानि बहूनि सन्ति। संस्कृत भाषायाम् एवं विधं सामर्थ्यं वर्तते यत् कोऽपि मलरहितो जनः, निष्कलो जनः, कुटिलबुद्धिरहितो जनः निष्ठया श्रद्धया अश्रद्धया वापि यदि संस्कृतशास्त्राणि पठति, वेदादि शास्त्राणि पठति, उपनिषदाम् अध्ययनं करोति, नीतिशास्त्राणाम् अध्ययनं करोति, धर्मशास्त्राणाम् अध्ययनं करोति, रामायण महाभारतादि ग्रन्थानाम् अध्ययनं करोति, तदा नूनं तस्मिन् मनुष्ये स कस्यापि देशस्य निवासी भवेत् अनितर साधारण प्रभाव पतिष्यति एव यदि तत्र चेतना वर्तते, चैतन्यं वर्तते चेत्। प्रस्तर खण्डोपि प्रवहमाणो भवितुम् अर्हति। एवं विधं सामर्थ्यं संस्कृत भाषायां वर्तते। अहं भवतां स्मरणार्थं वदामि यत् दारा शिकोह नाम मुस्लिम शासकः भारतवर्षीयः प्रायः 400 वर्ष पूर्वं
काशीम आगतः तत्र विद्वद्भ्यः संस्कृत शिक्षां स प्राप्तवान्, उपनिषदाम् अध्ययनं कृतवान्। उपनिषदाम् अध्ययनानन्तरं स अतीव प्रभावितः सञ्जातः, अतीव। मया व्याख्यानावसरे, उपनिषदां व्याख्यानावसरे एषः प्रसङ्गः स्थापितः अपि। फारसी भाषायाम् उपनिषदाम् अनुवादं कृतवान् शिर्रे अकबर इति नाम्ना। छिपी हुई किताब गुप्त पुस्तकम् इति कुराणे कुत्रचित् उल्लिखितम् अस्ति। तदेव गुप्त पुस्तकम् उपनिषद अस्ति इति स घोषितवान् दाराशिकोः। मुस्लिमाः अपि, अन्येपि बहवः मुस्लिमाः सन्ति। अब्दुल रहीम खान खाना वर्तते, नय तत्र खेटकौतुकम् इति तस्य ग्रन्थः वर्तते। उर्दू भाषा मेलनपूर्वकं, हिंदी भाषा मेलनपूर्वकं, संस्कृतं मनोविनोदपूर्वकं तेन विरचितम् अब्दुल रहीम खान खाना महोदयेन। अत्र काश्याम् अस्माकं मित्रैः मुस्लिम संस्कृत संरक्षण मंच इति एका संस्था स्थापिता वर्तते। सम्यक् सा संस्था प्रायः 15 वर्षेभ्यः कार्यं करोति। तत्र मुस्लिमैः कृतं योगदानं तत्र तैः प्रकाश्यते, समाज समक्षं तत्र आनीयते। तया संस्थया सम्यक् रूपेण कार्यं क्रियते। इदानीमपि भवन्तः जानन्ति, गुलाम दस्तगीर महोदयः मुंबई नगरे वर्षीयान् अतीव वृद्धः प्रायः 90 वर्षीयः विराजते, संस्कृत विद्वान्। स वेद विद्वान् वर्तते। तस्य व्याख्यानम् अस्माभिः श्रुतं काश्याम्। यदा सः काशीम् आगतः तदा तस्य व्याख्यानं कारितं संस्कृत विश्वविद्यालये। सम्यक् व्याख्यानं कृतवान्, सम्यक् शुद्धं संस्कृतं वदति। तत्र हृदये तस्य संस्कृतं राजते। मुस्लिमः वर्तते, स्वधर्म पालनं करोति, परन्तु संस्कृतम् अपि सेवते। एवं रूपेण ये संस्कृत संपर्के आगताः, कुत्रत्योपि भवेत् स जर्मन देशीयो भवेत्, अमेरिका देशीयो भवेत्, ऑस्ट्रेलिया देशीयो भवेत्, इंग्लैंड देशीयो वा भवेत्, यदि संस्कृतेन सह संपर्कः सञ्जातः तदा संस्कृतस्य भक्तः सञ्जातः। भवन्तः जानन्ति, सम्पूर्णानन्द संस्कृत विश्वविद्यालयः पूर्वं महाविद्यालयः आसीत्। तदानीम् आङ्ग्लाः एव तत्र प्राचार्य पदं लभन्ते स्म। तत्र ग्रिफिथ नाम एकः प्राचार्य आसीत्, ग्रिफिथ संस्कृत महाविद्यालयस्य। तेन विचारितम्, अहं संस्कृत महाविद्यालयस्य प्राचार्यो जातः, तर्हि मया किमपि संस्कृतं ज्ञातव्यं। स संस्कृतम् अधीतवान्, पठितवान्, स अतीव तत्र पाण्डित्यम् अधिगतवान्। रामायणस्य अवलोकनं कृतवान्। रामायण कथायाः आदर्शेन स तथा प्रभावितः अभवत्, येन प्रभावेण स तत्र तस्य रामायणस्य आङ्ग्लानुवादं कृतवान्। पद्यानुवादम् आङ्ग्लवाची, आङ्ग्लभाषायां। सम्पूर्णानन्दे तत्स्थलं वर्तते। तत्र कार्यं समाप्य अन्ते एकं पद्यं लिखितवान्। इदानीमपि तत् पद्यं तत्र उट्टङ्कितं वर्तते। तत्र ग्रिफिथ स्मारकस्थलम् अस्ति तत्रैव। किं लिखति? तमसा तटकोकिलेन यच्चरितं कूजितमूर्जितं हरेः तदिहैव निषीदता सुखं ग्रिफिथेनात्मगिराप्यगीयत। रमणीयं पद्यं। तमसा तटकोकिलेन
वाल्मीकिना यत हरेः रामस्य यत् चरितं कुजितं ऊर्जितं चरितं कुजितं तत् इहैव अस्मिन् स्थाने एव स्थितेन मया ग्रिफिथ नामकेन आत्मगिरा आंग्लवाची अगीयत तस्य गानं कृत्वा अहमपि धन्य धन्यो जातः इति ग्रिफिथ महोदय कथयति। सत्य इयं घटना, इयम् अत्र कल्पना नास्ति। अन्येपि बहवः, थिबो महोदयः प्राचार्यपदम् अलभत, जे.एम्. बेलेन्टाइन् महोदयः प्राचार्य आसीत्, सोऽपि संस्कृतस्य अधीति आसीत्, लघुकौमुदीं लिखितवान् सः। सर्वे जनाः लघुकौमुद्याः बिभ्यति, बिभेति बिभीतः बिभ्यति, भयं कुर्वन्ति, परन्तु सः वैदेशिकः सन्नपि संस्कृत संस्कार रहितः सन्नपि संस्कृतम् अधीत्य लघुकौमुद्याः आंग्लभाषी लेखनं कृतवान्। लघुकौमुदी तस्य लभ्यते आंग्लभाषायाम्, एक्युरेट् वर्तते, तत्र कुत्रापि त्रुटिः नास्ति, यथा रूपं वर्तते, यथा वरदराजस्य लघुकौमुदी तथैव सम्यक् रूपेण तेन अनुदितं वर्तते बेलेन्टाइन् महोदयेन। एवमेव ये पाश्चात्याः विद्वांसः संस्कृत संपर्के आगताः ते तत्र प्रभाविताः, तेषां मानसं प्रफुल्लितं जातं। तर्हि अन्ताराष्ट्रियत्वं सूच्यते न वा? अन्तरराष्ट्रियत्वं स्वतः प्रकटीभूतं जायते। विल्सन महोदयस्य कथनं जानन्ति एव भवन्तः। स आश्चर्यम् अनुभवति संस्कृतम्। विल्सन महोदयः वदति, न जाने विद्यते किं तन् माधुर्यम् अत्र संस्कृते, सर्वदैव समुन्मत्ता येन वैदेशिका वयम्। हिन्दवः समुन्मत्ता भवन्ति अमेरिका देशे स्थित्वा, ऑस्ट्रेलिया देशे स्थित्वा, कनाडा देशे स्थित्वा, नीदरलैंड देशे स्थित्वा, विलायत देशे स्थित्वा अस्मदीया हिन्दवः इति नाश्चर्य विषयः। अयं तु आश्चर्यस्य विषयः नास्ति, यतोहि भवतां सर्वेषां रक्ते संस्कृतं प्रवहति, भवतां पूर्वजानां संस्कारे संस्कृतम् आसीत्। तर्हि भवन्तः इदानीं सर्वे संस्कृतं वक्तुं, संस्कृतं सेवितुं, संस्कृतं प्रचारयितुं बद्धपरिकराः इति आश्चर्यस्य विषयो नास्ति। इति तु कर्तव्यपालनं विधीयते। यदि एतत् न क्रियते तदा संदेहः भविष्यति, तदा प्रश्नः आयास्यति। परन्तु येषां संस्कृत संस्कारः नास्ति, ये तत्रत्या अफ्रीका देशवासिनः, तत्रत्या मूलनिवासिनः सन्ति, यदि तेऽपि संस्कृतशास्त्रैः सह परिचयं लप्स्यन्ते तदा तेऽपि विह्वला भविष्यन्ति। विल्सनः किं वदति? सर्वदैव समुन्मत्ता येन वैदेशिका वयम्। ये भारतीयाः सन्ति, हिन्दवः सन्ति, नेपालदेशवासिनः सन्ति, ते तु समुन्मत्ता भवन्त्येव। यतोहि तेषां तु परम्परायां वर्तते संस्कृतं, बहु उपयोगः अस्ति संस्कृतस्य। यदि सेवा न लभ्यते तर्हि ज्योतिर्विदः भूत्वा अपि कार्यं सञ्चालयन्ति, कर्मकाण्ड विचक्षणाः भवन्ति, यज्ञान् कारयन्ति, उपदेशकाः भवन्ति, बहवः मार्गाः सन्ति। भारतीयानां, नेपालकानां, विशेषतः
अग्रजन्मनाम अप्राप्त वृत्तिकानाम अपि संस्कृतम तत्र महत् उपकारम करोति। परंतु येषां तत्र कर्मकांडेन सह संस्कृतस्य संपर्को नास्ति, ते यदि संस्कृतम अधीत्य सेवां न लप्स्यन्ते, सेवां न प्राप्नुवन्ति, तर्हि संस्कृताध्ययनेन को लाभः तेषाम्? अतएव कथयति येन वैदेशिका वयं समुन्मत्ता भवामः इति वैदेशिक वचनं वर्तते। गेटे विद्वान् वर्तते जर्मन देशीयः, स अभिज्ञान शाकुन्तलस्य व्याख्यानं कृतवान्, आंग्लभाषायां सम्यक् अधीत्य स्वर्लोक भूलोकयोर् योः ऐश्वर्यं यदि वाञ्छसि प्रियसखे शाकुन्तलं सेव्यताम् इति तत्र उल्लिखितवान् गेटे महोदयः। इदानीम् अपि एतत्तु प्राचीना कथा मया तत्र स्मारिता। मैक्स् मूलरस्य कथापि वर्तते, शोपेन्हावरः वर्तते। बहुभिः संस्कृतस्य अध्ययनं कृतम्। स्वधर्म प्रचारार्थं संस्कृतस्य संस्कृतग्रन्थानां वेदादीनां च न्यूनताम् अन्वेष्टुं संस्कृतम् अधीतम्। परन्तु अधीत्य पश्चात् ते परिवर्तिताः, तेषां मानसं परिवर्तितम्। अस्माभिः कथम् एवं विचार्यते? एतत्तु विशालं वर्तते। बहूनि रत्नानि सन्ति, बहुरत्ना वसुन्धरा। समुद्रे बहूनि रत्नानि सन्ति, ततः किञ्चित् अपशिष्टं द्रव्यं समुद्रात् आदाय कश्चन बहिः आगच्छति, अन्तः गन्तुं न शक्नोति, तर्हि कथयति समुद्रे इदमेव लब्धम्, एतदेव अस्ति समुद्रे, अन्तः प्रवेशं विनैव। तर्हि तस्य कथनं सत्यं भविष्यति वा? तथैव संस्कृते किञ्चित् अधीत्य संस्कार विहीन रूपेण तत्र अधीत्य परंपरा विरहितम् अध्ययनं विधाय तस्य तात्पर्यम् अज्ञात्वैव अत्र एवं अस्ति, अत्र एवं अस्ति, एवं अस्ति इति विपरीत रूपेण उच्यते। समष्टि ज्ञानं विना तत् कथं सत्यं भविष्यति? एवं मैक्स् मूलरेण प्रायश्चित्तं कृतम् अन्ते तेन लिखितं यत् मया यत्किमपि वेदानां विषये उक्तं, कालनिर्धारण विषये उक्तं, तत् अनुमानमात्रं वर्तते। वस्तुतः वेदानां कालनिर्धारण विषये अस्माकं मतिः अपर्याप्ता वर्तते। शोपेन्हावरः एवमेव उक्तवान्, उपनिषदाम् अध्ययनं विधाय यदि जगति तले कुत्रापि ज्ञानस्य पराकाष्ठा वर्तते तर्हि उपनिषदि वर्तते, वेदेषु वर्तते, भारतवर्षे वर्तते, आर्यावर्ते वर्तते। आर्यावर्तः पुण्यभूमिर् मध्यम बिंद हिमालयो। किमर्थं पुण्यभूमि जाता? पुण्यजनानां निवासेन। तीर्थानि पुनन्ति सन्तः सतां विदुषाम् एवं सामर्थ्यं भवति, ते यत्र यत्र गच्छन्ति तत्रैव पुण्यतीर्थं जायते इत्यपि रहस्यं वर्तते। सतां निवासेनैव विदुषां निवासेनैव पुण्यतीर्थत्वं प्रमाणितं जायते। काशी अतएव सम्मान्यते जनैः। सर्व कोणेभ्यः सर्वदेशेभ्यः विद्वांसः समागत्य काश्यां निवसन्ति, सारस्वत साधनां कुर्वन्ति। अतएव काशी तीर्थस्थल रूपेण विख्याता वर्तते। एवमेव प्रयागस्यापि स्थितिः अस्ति। तथैव बहुत्र अस्माभिः श्रूयते। अहं तत्र
आसाम प्रदेशे गतवान् तत्रापि जना उक्तवन्तः अत्रापि काशी वर्तते, तत्रापि गुप्त काशी वर्तते, विश्वनाथ अपि तत्र आसीत्, अस्माभिः दर्शनम् अपि कृतं। तथैव उत्तर काशी तु अस्त्येव अस्माकम् उत्तराञ्चले, एवमेव तत्रापि गुप्त काशी तत्रापि वर्तते। एवमेव रूपेण यत्र यत्र विदुषां समवायः भवति तत्र काशी भवति। काशते प्रकाशते ज्ञानम यत्र सा काशी। काशी दीप्तौ प्रकाश स्वरूपम ज्ञानम यत्र भवति, यत्र ज्ञानिनः भवन्ति तत्र काशी। इदानीम् अहम अनुमिनोमि यद् भगवतः कृपया विदेशेषु भवन्तः सन्ति, बहवः ओहायो नगरतः इदं प्रसारणम् इदानीं जायमानं वर्तते। तत्र बहवः शताधिकाः संस्कृतजनाः सन्ति, संस्कृतविद्वांसाः सन्ति। अमेरिका देशे अहं जानामि सम्यक् रूपेण, गत्वा दृष्टवान् अपि। एवमेव ऑस्ट्रेलिया देशेपि शताधिकाः संस्कृतविद्वांसाः सन्ति। कनाडा देशे तथैव स्थितिः वर्तते। ते सर्वे विद्वांसः श्रीमद्भागवत कथा वाचनं कुर्वन्ति, सत्संगं कुर्वन्ति, कारयन्ति, यज्ञानाम् आयोजनं जायते, प्रवचनानि जायन्ते, सत्संगाः जायन्ते, सर्वत्र एवमेव स्थितिः। आचार विचाराः यथा भारतवर्षे पाल्यन्ते तथैव तत्रापि पाल्यमानाः दरीदृश्यन्ते साम्प्रतम्। तर्हि तत्रापि काशी गता, भवन माध्यमेन गता, भवतां माध्यमेन काशी तत्र गता। पुनः प्रकाशः इतः प्राक्काले तत्र गतः, पुनः इदानीं ततः अत्र आगच्छति। प्रकाशस्य आदानप्रदानम् अपि जायते। विज्ञानं पाश्चात्यदेशतः पौर्वात्यदेशं प्रति आयाति, ज्ञानं च पौर्वात्यदेशात् पाश्चात्यदेशं प्रति गच्छति, तत्र पल्लवितं भवति, पुनश्च परिभ्रमति जगति तले। यतो हि ज्ञानं कस्यापि एकदेशस्य न भवति। संस्कृतभाषा न केवलम् एकस्य राष्ट्रस्य, एकस्य देशस्य, एकस्य जातेः, एकस्य धर्मस्य, एकस्य संप्रदायस्य, एकस्याः सभ्यतायाः संस्कृतभाषा न, अपितु भाषेयं सर्वमानवानां वर्तते। भूतले केवलं नाम एकं मनो मानवानां महावैरि दुर्निग्रहम् येन वीरेण एतन् मनो निर्जितं वैरिणस्तेन अन्ये जितावानवा। भूतले, सर्वत्र भूतले भूतले वर्तते। इदानीं तु यातायात सौविध्यं जातं, वयं गच्छामः आगच्छामः परिभ्रमामः, सर्वं जानीमः पश्यामः, दूरभाषं कुर्मः, साक्षात् अमेरिकां पश्यामः, ततः अपि पश्यन्ति। इदानीं शतवर्षाभ्यन्तरस्य इयं कथा वर्तते। प्राक्काले 1000 वर्षपूर्वं, 200 वर्षपूर्वं, 500 वर्षपूर्वं, बुद्धकालतः पूर्वं किमासीत्? यानं नासीत्, विद्युत् व्यवस्था नासीत्, किमपि नासीत्। वर्तमानकाले यद् दृश्यते तथापि ज्ञानं गच्छति स्म, ज्ञानं गच्छति स्म। शास्त्राणि तदानीमपि गतानि, तदानीमपि गतानि। वाल्मीकि रामायणे, महाभारते सर्वस्यापि एशिया महादेशस्य चर्चा लभ्यते।
जावा देशस्य, सुमात्रा देशस्य, इंडोनेशिया देशस्य, जापान देशस्य, श्रीलंका देशस्य इत्येतेषां सर्वेषां देशानां तत्र वर्णनम् आयाति। रघुवंशे आयाति, कुत्रचित् महाभारते आयाति, रामायणे आयाति। कथं ते ऋषयः ज्ञातवन्तः? इंडोनेशिया देशे इदानीमपि रामलीलायाः प्रचलनं जायते। तदानीं तत्र सनातनधर्मानुयायिनः शासकाः अभूवन् पुरा, एवमेव बहुत्र अभूवन्। तस्य प्रभावः इदानीमपि दरीदृश्यते। मुस्लिमदेशेऽपि तस्मिन् रामलीलायाः तत्र विभागः, मन्त्रालयः वर्तते, तस्य व्यवस्था जायते। तर्हि संस्कृतमिदं न केवलं बलपूर्वकं प्रचारितम् अथवा प्रचार्यते, न केवलं द्रव्यं व्ययीकृत्य संस्कृतं प्रचारितं वा, अपि तु संस्कृते यद् वैशिष्ट्यम् अस्ति तेन वैशिष्ट्येन संस्कृतस्य प्रचारः जायते। वयमपि धन्याः भवामः, भवन्तः ये सन्ति। भवद्भिः एतत् नैव चिन्तनीयं यत् वयं संस्कृतस्य रक्षां कुर्मः, संस्कृतं प्रचारयामः इति न। संस्कृतसेवया स्वस्य रक्षा जायते। संस्कृतसेवया स्वस्य सम्मानस्यैव वृद्धिः जायते। संस्कृतं तु कदापि न नश्यति, यतो हि तत्र वैशिष्ट्यं वर्तते। वयं न करिष्यामः, कोऽपि अन्यः करिष्यति। कोराटोना नामक एकः विद्वान् वर्तते अमेरिकायां, सङ्केतम् अहं न जानामि। अत्रैव काश्यां स्थित्वा अधीतवान्। इदानीं मन्ये सः प्रायः 80 वर्षीयः स्यात्। अतीव विद्वान् वर्तते व्याकरणस्य। पंडित रघुनाथ शर्मणः सकाशात् तेन व्याकरणम् अधीतं। काशी तत्र बलिया जनपदे ते आसन्। काश्याम् आसन् सम्पूर्णानन्दे वेदांत विभागे विभागाध्यक्ष आसन्। तेषां शिष्य एकदा प्रायः 17 वर्षपूर्वं दीक्षांत समारोहे स मुख्यातिथिरूपेण आगता आसीत्। सम्पूर्णानन्दे अमेरिकातः समागतः वैदेशिकः विद्वान्, सम्यक् परिनिष्ठितं, शुद्धं, व्याकरणानुकूलं, गांभीर्ययुक्तं, यथा अस्माभिः उच्यते ततोपि गभीरं, एतावत् सरलं न किंचित् कठिनं संस्कृतं स अत्र उक्तवान्, व्याख्यानं कृतवान् संस्कृत भाषया। अस्माभिः दृष्टं पश्यतु, वैदेशिकः अस्ति, एकमपि वाक्यम् अशुद्धं न उक्तवान्। पोलेण्ड देशे अस्मदीयाः केचन शिष्याः अपि सन्ति, मित्राणि सन्ति। योगानंद नामकः एकः अस्ति, अत्रैव सम्पूर्णानन्दे आचार्यं कृतवान्। अपरः रुचिन्स्की तस्य अनुजः वर्तते, तस्य मातापि अत्र आसीत्। संस्कृतपरिवारः वर्तते। अत्र 12 वर्षाणि यावत् संस्कृतम् अधीत्य ते गताः सन्ति। ते सर्वेपि संस्कृतस्य प्रचारं प्रसारं कुर्वन्ति तत्र पोलेण्ड देशे। सद्य एव लोकभाषा प्रचार समिति उपवेशने, तत्र आभाषिक उपवेशने संपर्को जाता। तुलनात्मक धर्म दर्शन विभागे भी स अधीतवान्। तर्हि एवं रीत्या यदि अन्वेषणं क्रियते तर्हि सर्वत्र संस्कृतं वर्तते। यतोहि शुभपन्था कस्य नेष्टः, सुखं कः नेच्छति, परमानन्दं कः नेच्छति, परमानन्दः कथम् आयास्यति। बाह्य भौतिक विलासेन परमानंद प्राप्ति न भविष्यति, आत्मज्ञानेनैव परमानंद प्राप्ति भवति।
कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं समाः एवं त्वयि नान्यथे तोस्ति न कर्म लिप्यते नरे ईशावास्यमिदं सर्वं यत्किंच जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कस्यचित् धनम् इति का भाषा शिक्षयति। विश्वं भवत्वेकनीडं वसुधैव कुटुम्बकं सर्वे भवन्तु सुखिनः इति संस्कृतस्य सन्देशः वर्तते। एतस्मात् कारणात् संस्कृत भाषा अंतरराष्ट्रीय भाषा वर्तते। अंतरराष्ट्रीया जनाः विश्वस्मिन् वर्तमानाः सर्वेपि जनाः संस्कृत भाषाया अधिकारिणः भवन्ति। अतः भवद्भिः सर्वैः सनातन संस्कृतानुयायिभिः यः प्रयत्नः अनुष्ठीयमानो विद्यते अमेरिकादि देशेषु तं प्रयत्नम् अहम् अभिनन्दामि। यतोहि अस्माभिः अपि प्रयत्नः अद्य क्रियमाणाः सन्ति। भवन्तः जानन्ति साम्प्रतं लोकभाषा प्रचार समिति एका भारतवर्षे वर्तते। तस्य अंतरराष्ट्रीयं स्वरूपम् इदानीं निर्मीयते। आचार्य सदानंद दीक्षित महोदयः तस्य राष्ट्रीयाध्यक्षः। भारतवर्षस्य बहुषु राज्येषु तस्य शाखाः समुद्घाटिताः। एवं च अपरा संस्था यस्याम् अहम् अध्यक्षरूपेण वर्ते चातुर्वेद संस्कृत प्रचार संस्थानम्। तस्य राष्ट्रीयाध्यक्षरूपेण प्रायः 10 वर्षेभ्यः कार्यं क्रियमाणं वर्तते। प्रतिवर्षं संस्कृत यात्रायाः आयोजनं क्रियते। विभिन्नेषु स्थानेषु 20, 25, 30 जनान् आदाय यानं कृत्वा तत्र अस्माभिः जयतु संस्कृतं, जयतु संस्कृति, जयतु भारतं, जयतु भारतराष्ट्रं, जयतु विश्वं, जयतु मानवता इति उद्घोषणापूर्वकं भ्रम्यते। मुंबई नगरं वयं गताः, उत्तराञ्चलं वयं गताः, सिक्किम राज्यं वयं गताः, काष्ठमण्डपं वयं गताः। एकस्मिन् वर्षे नेपाल राज्ये भ्रमणं कृतम्। एवं रूपेण अभियानं प्रचलत् अस्ति अत्रापि चातुर्वेद संस्कृत प्रचार माध्यमेन। एवं च आचार्य वासुदेव द्विवेदी महोदयैः सार्वभौम इति शब्दस्य तात्पर्यं भवति अंतरराष्ट्रीयं। संस्कृतस्य कृते इंटरनेशनल इति पदस्य बोधकं पदम् अस्ति शुद्धं पदं सार्वभौम इति। सर्वभूमे अपत्यं सर्वभूमे, सर्वभूम्यां भवं सार्वभौमं, सार्वभौमः, सार्वभौम। अंतरराष्ट्रीयम् इति तु इंटरनेशनल इत्यस्य अनुकरणं वर्तते। अनुकरणं कृत्वा अन्ताराष्ट्रियम् इति रूरि इति कृत्वा तत्र लोपं कृत्वा अन्ता इति कुर्वन्ति, परन्तु तत् व्याकरणदृष्ट्या पूर्णं शुद्धं न जायते। कार्यं चलति, कार्यं चलेत्, यतोहि अस्माभिः बहुसंख्यकजनेषु कार्यं करणीयम् अस्ति, तर्हि किमपि सारल्यम् अपि आनेतव्यम्। एवमेव रूपेण भारतवर्षे इदानीं 17 संस्कृत विश्वविद्यालयाः स्थापिताः सन्ति। 17 सञ्जाता इदानीं। पुरा केवलं सम्पूर्णानन्द विश्वविद्यालयः आसीत्। तर्हि 17 विद्यालयाः, अनेके महाविद्यालयाः, अनेकानि नैकानि गुरुकुलानि तत्र संस्कृतिरक्षार्थं बद्धपरिकराणि सन्ति। नेपाल राष्ट्रेपि तत्र जागरणं जायमानं वर्तते। तत्र देवघट्टे महेश गुरुकुलं वर्तते, मन्ये भवद्भिः श्रुतं स्यात्। हरिहर गुरुकुलं वर्तते। गलेश्वर आश्रम संचालित गुरुकुलत्रयं देवघट्टे। त्रीण्यपि गुरुकुलानि स्वस्ववैशिष्ट्ययुक्तानि सन्ति। महेश गुरुकुले शिक्षिताः छात्राः अत्र वाराणस्याम् आयान्ति। ते अतीव योग्याः,
एवमेव अन्यत्रापि तत्र नेपालस्य पूर्वभागतः पश्चिमभागपर्यन्तं शिबिराणि सञ्चाल्यमानानि भवन्ति। सप्तप्रदेशेषु सप्त आभाषिक शिबिराणाम् ऑनलाइन शिबिराणाम् आयोजनं जातम्। 15 दिवसीय शिबिराणां मम सौभाग्यम् अस्ति। तत्र सर्वेषु शिबिरेषु अस्य जनस्य व्याख्यानं तत्र जातम्। सर्वे तत्र आह्वयन्ति, एतस्य शरीरस्य तत्र व्याख्यानं जायते सर्वत्र, एतं विना शिबिरं पूर्णं न जायते। एवं प्रेम प्रदर्शयन्ति तत्रत्याः जनाः। सर्वत्र व्याख्यानं जातम्। इदानीं कानिचन शिबिराणि अवशिष्टानि अपि सन्ति, तत्रापि व्याख्यानं भविष्यति। एवं रीत्या अन्ताराष्ट्रीय रूपेण संस्कृतस्य जागरणं जायमानं वर्तते। भवन्तः तत्र सन्ति, तत्रापि विश्वविद्यालयेषु यदि भवद्भिः अन्वेषणं क्रियते, सम्पर्कः स्थाप्यते, ऑक्सफोर्ड यूनिवर्सिटी मध्ये तत्र संस्कृत विभागाः सन्ति, तत्र चेयर वर्तते, संस्कृत चेयर अस्ति, यत्र मैक्स मूलरः अपि स्थितः आसीत्। श्रेष्ठजनाः तत्र वर्तन्ते, तैः सह सम्पर्कः अपि विधेयः। स्थानीयजनैः सह अपि सम्पर्कं विधाय संस्कृतं प्रचारणीयम्। तत्रत्याः ये जनाः सन्ति तेऽपि सम्मेलनीयाः। यदि तेषां प्रवेशः भविष्यति चेत् उत्साहवर्धनं भविष्यति अस्माकं जनानाम् अपि। हाँ, पश्यन्ति, सोऽपि पठति, वयं न कथं पठेम, अस्माभिः तु अवश्यं पठनीयम्। इयं दुर्दशा अस्माकं जाता। कोऽपि वैदेशिकः अमेरिकातः समागत्य अत्र यदि उपदेशं ददाति, उपदिशति, तदा ध्यानेन शृण्वन्ति जनाः। ओ, कश्चन मुस्लिमः उपदिशति, ध्यानेन शृण्वन्ति, सोऽपि करोति। वयं किं कुर्मः? अस्माकं तु स्वकीयं रिक्थं वर्तते, अस्माकम् अस्ति, तर्हि अस्माभिः उपेक्षा कृता, संस्कृतस्य उपेक्षा अस्माभिः कृता, ध्यानं न दत्तम्। अतएव तस्य महिमानं विलोक्य अन्ये तत्र शिक्षां गृहीतवन्तः, तर्हि ते उपदिशन्ति इदानीम्। एवं स्थिति न भवेत्। अहं यदा कदा वदामि, भारतवर्षेऽपि सर्वक्षेत्रेषु वैदेशिकानां सहयोगः अस्माभिः गृह्यते। यतोहि मोबाइल निर्माण क्षेत्रे इदानीं मोदी महोदयाः किमपि जागरणं कुर्वन्तः सन्ति, परन्तु अभियान्त्रिककार्येषु, वायुयान निर्माणादि कार्येषु, औषधादिषु बहुत्र वैदेशिकानाम् अपि सहयोगाः लभ्यन्ते। शिक्षा व्यवस्थापि सेमेस्टरादि पद्धतयः, तत्र चॉइस बेस्ड क्रेडिट सिस्टम किमपि भवति। तत् अमेरिकायां यत् या व्यवस्था प्राचीना जायते, तर्हि शनैः शनैः तत्र अन्य देशेषु प्रसरति, इदानीम् अत्रापि आयाति। तर्हि एवं न भवेत्। संस्कृतार्थम् अपि कश्चन जनः आगच्छेत् शिक्षयितुम्, एवं स्थितिः न स्यात् इति अहं बोधयन् अस्मि यदा कदा। तर्हि अस्माभिः ध्यानं देयम्। यतोहि संस्कृतम् अन्य कल्याणार्थं न स्वकल्याणार्थं। यतोहि वयं केवलं शरीरमात्रं न, एतत् शरीरं तु सर्वेषां पार्श्वे वर्तते। पांचभौतिकं शरीरं सर्वेषां पार्श्वे वर्तते। अध्ययनमपि सर्वे कुर्वन्ति, धनमपि सर्वेषां पार्श्वे वर्तते, परन्तु अस्माकं यः सम्मानः सञ्जायते जगति तले, किमर्थं? संस्कृताश्रयेण। संस्कृतं सम्मानं ददाति। विद्या ददाति विनयं, विनयाद् याति पात्रतां, पात्रत्वात् धनमाप्नोति, धनात् धर्मः, धर्मं ततः सुखम्। अत्र मन्ये बहवः नेपाल सम्बद्धा जना अपि अनेन कार्यक्रमेण सम्बद्धाः सन्ति।
तत्र एकः नेपाली कवि पूर्वम् उक्तवान् नेपाली भाषायां, सारे सुन्दर बन्नु पर्दछ भने बोली सिकौं संस्कृत, विद्यालय बढी जान्छ रूप सहजै मिल्ला बडो इज्जत। भवन्तः स्मरन्ति वा? एतत् उक्तवान्। राम्रो पार्छ न हारले मुकुटले, न स्नानले फूलले, बाजु बन्द किरीट औँठी र चुरा, अस्कोट सुरुवालले। साह्रै सुन्दर बन्नु पर्दछ भने बोली सिकौं संस्कृत, विद्यालय बढी जान्छ रूप सहजै मिल्ला बडो इज्जत। जिस भाषा की ऋषि मुनियों ने भागीरथी बहाई, जिस निधि की रक्षा में अपनी सारी आयु बिताई, उनके कुल की ही यह देखो कैसी करुण कहानी, जहाँ सिंधु था आज वहीं पर नहीं बिंदु भर पानी। भवन्तः अपि तथैव सन्ति, ऋषि वंशजा एव। भवतामपि सर्वेषां श्रोतॄणां पूर्वजाः ऋषयः एव। एक बार भी तो दोहरा दें अब भी वह इतिहास, फिर से इस उजड़े मधुवन में लहराए मधुमास। कंठ कंठ से साम गान का तान मधुर फिर फूटे। ऋग्मी महोदयस्य पिता पैदिकः विद्वान्, तथा विधे भूटानस्य दुर्गमे स्थाने स्थित्वापि स सर्वां संहितां कंठस्थीकृतवान्। एवं विधा परंपरा भवताम् आसीत्। फिर से इस उजड़े मधुबन में लहराए मधुमास, कंठ कंठ से साम गान का तान मधुर फिर फूटे। अब से ऋषिकुल में सुरवाणी का मृदु तार न टूटे। संस्कृत को कुछ कठिन समझकर जो पढ़ने से डरते हैं, वे और कौन सा भारी कठिन काम कर सकते हैं। संस्कृत तो कठिन नहीं, अन्यत् किम कर्तुं शक्नोति भवान्। फिर संस्कृत तो बहुत सरल है, इसे कठिन बतलाना अपनी ना समझी है भारी या एक बहाना। यदा वैदेशिकाः संस्कृतात् न बिभ्यति तर्हि हिन्दवः सनातन धर्मानुयायिनः बौद्धाः जैनाः कथं बिभ्यति। उपसंहारं कर्तुम् इच्छामि। बौद्धानां सर्वे ग्रन्थाः महायान संप्रदायस्य संस्कृत भाषायां निबद्धाः सन्ति। मूल माध्यमिक कारिका संस्कृत भाषायां, बोधिचर्यावतारः संस्कृत भाषायां, न्याय बिंदु संस्कृत भाषायां, प्रमाणवार्तिकम संस्कृत भाषायां, तत्व संग्रह संस्कृत भाषायां, महायान सूत्रालंकारः संस्कृत। गणना नास्ति। निदर्शन रूपेण 65 ग्रंथानाम् अहं नामानि गृहीतवान्। असंख्य ग्रंथाः सन्ति संस्कृत भाषायां। स्तुति अपि वर्तते। बौद्ध स्तोत्राणि सन्ति संस्कृत भाषायां निबद्धानि। यदि पाठः क्रियते तर्हि अस्माभिः ज्ञातुं न शक्यते यत् बौद्ध स्तोत्रम् अस्ति वैदिक स्तोत्रम् अस्ति वा। एवं विधानि परिनिष्ठितानि स्तोत्राणि संस्कृत भाषायां निबद्धानि। इदानीं लभ्यन्ते तिब्बत भाषायां सुरक्षितानि सन्ति। सारनाथात् शनैः शनैः तिब्बती भाषातः तत्र अनुवादं कृत्वा उद्धरणं कृत्वा इदानीं प्रकाश्यमानाः सन्ति ग्रन्थाः तिब्बती। तथा साहित्यं सुरक्षितम् आसीत् संस्कृतस्य। जैनानामपि बहवः ग्रन्थाः संस्कृत भाषायामेव सन्ति। जैन धर्मस्य मुख्य ग्रन्थः यद्यपि तत्र प्राकृत भाषापि अस्ति, बौद्धानां पाली भाषापि अस्ति, परन्तु संस्कृतस्य मुख्यत्वं तत्र विद्यते। अनंत जैन दर्शनस्य श्लोकः अनंत विज्ञानमतीत दोष मबाद्य सिद्धांत ममर्त्य पूज्यम श्रीवर्धमानं जिनमाप्त मुख्यम स्वयं भुवं स्तोतुमहं यतिष्ये। संस्कृतं समाश्रितं जैनैः बौद्धैः चार्वाकैः अपि।
इदानीं तु भारते ये क्रिश्चियन धर्मानुयायिनः सन्ति तेपि संस्कृतस्य समाश्रयणं कुर्वन्ति शनैः शनैः। ते ज्ञातवन्तः यद् भारतवर्षे नेपाले वा धर्मप्रचारः करणीयः तदा किमपि संस्कृतस्य ज्ञानम् आवश्यकम् अस्ति। संस्कृतप्रशिक्षणं कुर्वन्तः सन्ति तेपि। भ्रमः भवेत् येन जनाः अस्मदीयम् एव मत्वा अत्र आगच्छेयुः। सहना भवतु सहनौ भुनक्तु इति मन्त्रपाठं कुर्वन्ति क्रिश्चियन धर्मानुयायिनः। अहं दृष्टवान्, प्रत्यक्षतः दृष्टवान्। संगच्छध्वं संवदध्वम् इति वदन्ति। एवं विधा उपदेशः कुत्र वर्तते? वेदोपदेशः इति महिमा वर्तते संस्कृतभाषायाः। परन्तु केवलं महिमा वर्णनेन कार्यं न चलिष्यति। महिमा वर्णनं केवलं भवताम् उत्साहवर्धनार्थम् अस्माभिः किञ्चित् विहितं, परन्तु अस्माकं परमं कर्तव्यं यत् बालाः शिक्षणीयाः, युवानः शिक्षणीयाः, वृद्धाः शिक्षणीयाः। संस्कृतशिक्षणे तत्र वयः सीमा नास्ति। कोऽपि तत्र ज्ञानं प्राप्तुं शक्नोति। वृद्धानां कृते तत्र श्रीमद् भगवद्गीताया कक्षा सञ्चालनीया, तत्र व्याख्यानं भवेत्, सरल सरल वाक्यानां प्रयोगः भवेत्, संस्कृतसम्भाषणस्य प्रशिक्षणं भवेत्, येन तत्र दलनिर्माणं भवेत्, कार्यकर्तृनिर्माणं भवेत्। एवं रूपेण भवन्तः 100 जनानां दलं कथं कार्यं करणीयम् इति भवन्तः सर्वेपि। अस्माकं घनश्याम महोदयः तत्र अमेरिका देशे अपरः डॉक्टर लक्ष्मीनारायण महोदयः, अस्माकम् अन्यः श्री देवीचरण महोदयः, अपरेपि बहवः सन्ति। खेम अधिकारी महोदयः, एतेषां सर्वेषां ज्ञानम् अस्ति कथं कार्यं करणीयं। दृष्टवन्तः ते अत्र स्थित्वा। तथैव तत्र अस्माकं कनाडा देशे अस्माकं खेम नेपाल महोदयः वर्तते। अस्माभिः साकम् एव काश्यां स्थितवान्। तत्र ऑस्ट्रेलिया देशे अस्माकं श्रीमान् तारा भण्डारी महोदयः वर्तते। स मित्रलाल अधिकारी वर्तते। हरिहर आचार्याः सन्ति। बहवः सन्ति तत्र जनाः। परन्तु उत्साह जागरणार्थं किमपि अस्माभिः अयोग्यः पुरुषः नास्ति। योजकस्तत्र दुर्लभः, योजकत्वेन भाव्यम्। एतदर्थं विशेषेण घनश्याम रेग्मी महोदयः अस्माकम् अतीव प्रियः मित्रं वर्तते। यद्यपि सः गुरुवत् गुरुरिव तत्र माम् अभिनन्दति, सम्मानं च प्रददाति। अविच्छिन्न रूपेण तेन सह छात्रकालात् एव अस्माकं सम्बन्धः प्रचलति। अहेतुकी तत्र कृपा तस्य वर्तते, सर्वदा स्मरणं करोति। अतएव मम अतीव प्रियः उत्साहसम्पन्नोऽपि वर्तते, यद्यपि वृद्धोऽपि वर्तते। वयः तत्र मत्समकक्षी एव वर्तते। तथा किञ्चित् अधिकः भवेत् न्यूनं वा भवेत्, परन्तु अधिकम् अन्तरं नास्ति। वृद्धता इदानीम् आगता, परन्तु तस्य उत्साहे वृद्धता नास्ति। रेग्मी महोदयस्य उत्साहे तत्र कार्यकरणे तत्र नावीन्यं दृश्यते इदानीं। तर्हि तन्नावीन्यं भवतां वर्धताम्। संस्कृतं वद इति माध्यमेन तत्र सर्वत्र जागरणं भवेत्। अन्येपि उपक्रमाः भवद्भिः तत्र भौतिकरूपेणापि बालबालिकानां शिक्षणं विधाय, वृद्धानां शिक्षणं विधाय किमपि अवश्यमेव अमेरिका देशे करणीयम्। एतत् मानवानां रक्षणाय परमावश्यकं वर्तते। संस्कृतम् अधीत्य कुत्रापि कस्मिन्नपि देशे गम्यते। सर्वे जानन्ति। अहं तत्र बहुभिः वैदेशिकैः सह वार्तां कृतवान्। अहं संस्कृत प्रोफेसर इन वाराणसी इति उच्यते। तर्हि ते जानन्ति संस्कृत इति। ते शब्दकोशे तत्र संस्कृतपदं वर्तते। ते जानन्ति संस्कृत इति इंडोलॉजी इति कृत्वा तत्र लिंक कुर्वन्ति तस्य। तर्हि सम्मानं कुर्वन्ति। तत्र बफेलो नगरे तत्र किञ्चित् अधिकं निरीक्षणं कृतवान् एकः। न जाने
कोऽपि आतंकवादी गतवान् भवेत् किं भवेत् स अतीव बारं मम हस्तस्य चित्रं हस्तयोः चित्रं गृह्णाति एवं करोति अधिकं समयं स तर्हि अहम् उक्तवान् I am Sanskrit professor in Varanasi in India. You can see this my identity card, personal identity card. एवं अहं तत्र उक्तवान् तर्हि स प्रसन्नो भूत्वा गम्यतां नाउ यू आर सेफ इति उक्तवान् नाउ यू आर सेफ इति शब्दम् इदानीम् अपि अहं स्मरामि तर्हि एवं प्रेम सर्वेषां जनानां संस्कृतम् इति श्रुत्वा जायते संस्कृत विद्वान् इत्युक्ते अयं सत्यवादी अस्ति अयं परोपकारी अस्ति अयं विश्व कल्याणकर्ता अस्ति अयं चौरः नास्ति अयं वञ्चकः नास्ति अयं धूर्तः नास्ति अयं बलात्कारी नास्ति अयं परपीडकः नास्ति अयं विश्व कल्याण चिन्तनकर्ता अस्ति संस्कृत विद्वान् अस्ति एवं विधा भावना सर्व विश्व मानवानां जायते अतएव अस्माभिः संस्कृतं पठनीयं संस्कृतं रक्षणीयम् एभिर्यो बचोभिः अत्र वार्ता संयोजकेभ्यः सर्वेभ्यः स्वपक्षतः हार्दान् साधुवादान् विनिवेदयामि आगामिनि काले पुनरपि भवतां यदा आह्वानं भविष्यति तदा पुनः सेवार्थं समुद्यतो भविष्यामि एभिरेव वचोभिः स्ववाक् व्यापारं समापयितुम् इच्छामि संस्कृता मे भवेद् वाणी संस्कृतं मे भवेन् मनः संस्कृतो मे भवेत् कायः संस्कृतं मम जीवनम् नमो नमः हरि ओम तत्सत् नमो नमः।